आद्यास्तोत्रम्। ॐ नमः आद्यायै। श्रेणुवत्स प्रवक्ष्यामि आद्यास्तोत्रं महाफलम्। यः पठेत् सततं भक्त्या स एव विष्णुवल्लभः। मृत्युव्याधिभयं तस्य नास्ति किञ्चित् कलो युगे। अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि। द्वौ मासौ बन्धनान् मुक्तिर्विप्रवक्त्रात् श्रुतं यदि। मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि। नौकायां सङ्कटे युद्धे पतनात् जयमाप्नुयात्। लिखित्वा स्थापयेत् गेहे नाग्निचोरभयं क्वचित्। राजस्थाने जैनीत्यां प्रसन्ना सर्वदेवता। ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च